पितृपक्षिराैकदशि च नियतने अवश्यश्रवत्पटन्करा श्रीविष्णुस्तुति नमः क्षीराब्धिवासाय नागपर्यङ्कशायिने नमः श्रीकरसंस्पृष्ट दिव्यपादाय विष्णवे नमस्ते योगनित्राय योगान्तर्भाविताय च दार्क्षासनाय देवाय गोविन्दाय नमो नमः क्षीराधिकल्लोलस्पृष्टमात्राय चार्गिने नमो रविन्दपादाय पद्मनाभाय विष्णवे भक्तार्चितसुपादाय नमो योगप्रियाय वै शुभाङ्गाय सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सुललाटाय च कृणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुवक्षसे सुनाभाय पद्मनाभाय वै नमः सुब्रुवे चारुदेहाय चारुदन्ताय चागिने चारुजङ्घाय दिव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदाघृते धर्मप्रियाय देवाय वामनाय नमो नमः असुरघ्नाय चोग्राय रक्षोघ्नाय नमो नमः देवनामादिनाशाय भीमकर्मकृते नमः नमस्ते लोकनाथाय रावणान्तकृते नमः